श्रीमद्भगवद्गीता पतामध्यायम् विभूतियोगम् श्रीभगवानुवाच भूय एव महाभाहो शृणु मे परमं वच यत्तेऽहम् प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरगणाः प्रभवं न महर्षय अहमादिर्हि देवानां महर्षीणां च सर्वश यो मामजमनाधिं च वेत्तिलोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः क्षमा सुखम् भवो भावो भयं चाभयमेव च चा। अहिंसा तुष्टे तवो दानं यशो यशा भवन्ति भावा भूतानाम् मत्त एव पृथग्विधा महर्षय सप्त पूर्वे चत्वारो मनवस्तधा मद्भावा मानसा जादा येषाम् लोग इमा प्रजा एदाम् विभूतिम् योगम् च मम यो वेत्ति तत्त्वदा सोऽविगस्वेन योगेन युज्यतेनात्र संशया अहम् सर्वस्य प्रभवो मद्ध सर्वं प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्निता मच्चित्थामगतप्राणा बोधयन्द परस्परम् कथयन्दश्च माम् नित्यम् तुष्यन्ति चरमन्दि च तेषाम् सततयुक्तानाम् ददामि बुद्धियोगं तम् येन मामुपयान्ति ते तेषामेवानुकम्बार्थम् अहमज्ञानजं तम नाशयाम्यात्मभावस्थो ज्ञानदीबेन भास्वता अर्जुन उवाच परम् ब्रह्म परम् धाम पवित्रम् परमं भवान् पुरुषम् शाश्वतम् दिव्यम् आदिदेवमजं विभुम् आहु स्त्वा सर्वे देवर्षीर्नारदस्तधा असिदो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेदधृदम् मन्ये यन्मां वदसि केश वा न हि ते भगवन्व्यक्तिम् विदुर्देवानदान वा पुरुषोत्तमा भूदभावन भूदेश देवदेव देव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतया याभिर्विभूतिभिर्लोगा इमांस्त्वम् व्याप्य तिष्ठसि कथम् विद्यामहम् योगिम् त्वाम् सदा परिचिन्तयन् केशु केशु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगम् विभूतिम् च जनार्धना भूय कथय तृप्तिर्हि शृण्वतो नास्ति मेऽतम् श्रीभगवानुवाच हन्त ते कथयिक्ष्यामि दिव्या ह्यात्मविभूतया प्रधान्यतः कुरु श्रेष्ठ नास्त्यन्दो विस्तरस्य मे अहमात्मा गुढाकेश सर्वभूताशयस्थिता अहमादिश्च मध्यम् च भूतानामन्दत्यानामहम् विष्णो ज्योतिषां रविरंशुमान् मरीचिर्मरुदामस्मि नक्षत्राणामहं शशी वेदानाम् सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणा मनश्चास्मि भूतानामस्मि चेतना रुद्राणाम् शङ्करश्चास्मि वित्तेषो यक्ष रक्षसा वसूनाम् मेरुशिखरिणामहम् पुरोधसाम् च मुख्यम् विद्धि पार्थ सेनानीनामहं स्कन्ध सरसामस्मि सागर भृगुरहं भृगुरहम् गिरामस्मेगमक्षरम् यज्ञानाञ्च स्थावराणाम् हिमालया अश्वत्थ सर्ववृक्षाणाम् देवर्षीणाम् च नारदा गन्धर्वाणाम् चित्ररथ सिद्धानां कपिलो मुनि उच्चैश्रव विद्धि मृदोद्भवन् ैरावतङ्गजेन्द्राणाम् नराणां च नराधिपम् आयुधानामहं वज्रं वज्रम् धेनूनामस्मि कामधोक् प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वासुकी आनन्दश्चास्मि नागानाम् वरुणो यादशामहम् पित्यूनामद्यमाचास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानाम् कालकलयतामहम् मृगाणाम् च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणा पवनः रामशस्त्रभृदामहम् जशानामगरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गाणामादिरन्दश्च मध्यम् चैवाहमर्जुना अध्यात्मविद्याविद्याना वादप्रवददामहम् अक्षराणामदारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयकालो दादाहम् विश्वदोमुख मृत्युसर्वहरश्चाहम् उद्भवश्च भविष्यता कीर्तिश्रीर्वाक् नारीणा स्मृतिर्मेधाविदि क्षमा बृहस्तास्म तदा साम्ना गायत्री चन्दसामहम् मासानाम् मार्गशीर्षोऽहम् मृदूनाम् कुसुमाकर द्यूतम् चलयदामस्मि तेजस तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववदामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानाम् धनञ्जय मुनीनामप्यहं व्यास कवीनामुशना कवी दण्डोदमयदामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवदामहं यच्छापि सर्वभूतानां बीजं तदहमर्जुना न तदस्ति विनायल् स्यात् मया भूतम् चराचरम् नान्दोऽस्ति मम दिव्यानां विभूदीनां परं तपा एषदूषद प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमल्सत्वम् श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वम् मम अथवा बहुनैतेन किम् तवार्जुना विष्टभ्याहमिदम् कृष्णम् एकांशेन स्थिरो जगत् इति श्रीमद्भगवद्गीतासु वनिषन्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन विभूतियोगो नाम दशमोऽध्यायः ॐ नमो भगवते वासुदेवाय